सर्वेभ्यः नमो नमः। अद्य अहं डॉक्टर अनिल कुमार शर्मा, प्राध्यापकः राजकीय वरिष्ठोपाध्याय संस्कृत विद्यालयः विराटनगरं भवतां संस्कृतानुरागिणां कृते भगवन् मदीय देशे सुखिनो जना भवन्तु इति संस्कृत विभागीयां प्रार्थनां गायामि। प्रिय संस्कृतानुरागिणः छात्र छात्राः, राजस्थाने संस्कृत शिक्षा विभागे या संस्कृत प्रार्थना चलति सा तादृशी प्रार्थना अन्यत्र कुत्रापि नास्ति। अस्याः प्रार्थनायाः भावः सर्वोत्तमः वर्तते। वयम् एतस्य पूर्वं सामान्य अर्थस्य चर्चां कुर्मः, पश्चात् गायनाभ्यासं करिष्यामः। प्रार्थना शब्दस्य अर्थः अस्ति प्रकृष्ट अर्थना, उत्कृष्ट निवेदनम, प्रकृष्ट याचना। यदि परमात्मना याचना एव क्रियते तर्हि सामान्य अर्थना, सामान्य याचना न, प्रकृष्ट याचना करणीया। तदा एव परमात्मा अस्मासु प्रसीदति। यावत् प्रार्थनायाः भावः अर्थः मनसि न भवति तावत् तस्य गायने रतिः न भवति, सम्यक् गतिः न आयाति, आनन्दानुभूतिः अपि न भवति। यदा अन्तःकरणे आनन्दानुभूतिः भवति तदा एव परमात्मा प्रसन्नः भवति। अतः तदर्थं प्रार्थनायाः वैशिष्ट्यम् अस्माकं मनस्सु भवेत्। एतदेव मनसि निधाय अहम् एतस्य अर्थस्य सामान्य चर्चां करिष्यामि। भगवन्, हे परमेश्वर, मदीय देशे, मम देशे, भारते देशे जनाः, मनुष्याः सुखिनो भवन्तु। पश्यन्तु, एतादृशी प्रार्थना समस्त राष्ट्रस्य सुखकामनां करोति, अन्यत्र कुत्रापि नास्ति। अत्रैव एतद् वैशिष्ट्यं। संस्कृत विभागे बहु अद्भुतः विभागः अस्ति, बहु उत्तमः विभागः अस्ति। पश्यन्तु, सर्वे जनाः सुखिनो भवन्तु। सर्वे यद् अत्र जनाः सुखिनो भवन्तु इति बहुवचने प्रयोगः अस्ति, तर्हि कस्य सुखं नास्ति इत्युक्ते स्वस्यापि सुखम् अस्ति। सर्वेपि मेधाविनश्च सर्वे गुणशालिनो भवन्तु। सर्वे भारतीयाः मेधाविनः भवन्तु, बुद्धिमन्तः भवन्तु, मेधाशीलाः भवन्तु, गुणशालिनश्च भवन्तु, निर्गुणाः न गुणान्विताः भवन्तु। विश्वेश, हे विश्वस्य ईश्वर, हे विश्वमूर्ति, हे विश्वमूर्ति, विश्वम मूर्ति यस्य सह विश्वमूर्ति, समस्त संसारः एव यस्य मूर्ति अस्ति तादृश हे परमेश्वर, हे विश्वमूर्ते, तथा करुणा विधेया, तादृशी करुणा भवद्भिः कर्तव्या, भवता करणीया, यत् अस्मिन् स्वाधीन भारते, एतस्मिन् स्वतंत्र भारते देशे सर्वे जनाः सुखं मुदिताः वसन्तु, सुखपूर्वकं प्रसन्नता युक्ताः वसन्तु, निवसन्तु, सर्वे सुखिनः मुदिताश्च वसन्तु। हे भगवान, मदीय देशे सर्वे जनाः सुखिनो भवन्तु। पूज्य स्व पूर्वजानां, पूजन योग्य सम्माननीय अस्माकं ये पूर्वजाः सन्ति, तेषां पूर्वजानां ऋषीणां महर्षिणां रीतिं, पुनः प्रशस्त नीतिं, उत्कृष्ट दृढ़ नीतिं, निज संस्कृतिं, भारतीयां संस्कृतिं या पुराणी अस्ति, प्राचीना अस्ति, तादृशीं प्राचीनां भारतीयां संस्कृतिं सुधियः विद्वज्जनाः न विस्मरन्तु, विस्मरणं न कुर्वन्तु। भगवन्, मदीय देशे सर्वे सुखिनः भवन्तु। हे परमात्मन्, भवान् सर्वज्ञ अस्ति, सर्वं जानाति। हे सर्वज्ञ, सर्वे वदन्ति न भगवान् कणे कणे विराजते, तो तत्सर्वं वक्तव्यं भगवान् कणे कणे अस्ति, कणः कणः भगवती अस्ति, तदा पूर्णता आयाति। अतः परमात्मा अस्ति सर्वज्ञ। हे सर्वज्ञ, हे दयालु, हे दयानिधान, भारते प्रसादं कुरु, आनंदं कुरु, समस्त भारते आनंदं कुरु। गेहेषु गृहेषु गोरसानां, गोदुग्धानां सरितः नद्यः पुनः सरन्तु, पूर्वकालवत् पुनः प्रवहन्तु। पूर्वं गृहे गृहे गोरसम् आसीत्,
गृहे गृहे गावः पाल्यन्ते स्म गोदुग्धं प्रचुर मात्रायामासीत्। हे परमेश्वर, पुनः गृहे गृहे गावः भवन्तु, गवां दुग्धं भवतु, पुनः गो दुग्धस्य नद्यः सरन्तु प्रवहन्तु। भगवन्, मदीय देशे सर्वे जनाः सुखिनः भवन्तु। प्रभो, हे परमेश्वर, हे समर्थ, प्रभु नाम समर्थ है। हे समर्थ, हे सक्षम ईश्वर, अस्मदीया भूमि भारतीया भूमि सदा सर्वदा अन्नपूर्णा भवतु, अन्नेन भरिता भवतु, अन्नयुक्ता भवतु, सर्वदा अत्र अन्नं भवेत्। स्वावलंबनस्य सर्वे सर्वेपि जनाः स्वावलंबनस्य पाठं पुनः पठन्तु। पूर्वम् अस्माकं देशे स्वावलम्बी आसीत्, पुनः भारतं स्वावलम्बी भवेत्, भारतस्य सर्वे जनाः स्वावलम्बिनः भवेयुः इति कामना। हे भगवन्, मदीय देशे सर्वे सुखिनः भवन्तु। साहित्य सेवनेन विज्ञान वर्धनेन, साहित्य उत्कृष्ट साहित्य सेवन द्वारा विज्ञान विशेष ज्ञान प्राप्ति, विशेष ज्ञान वर्धन द्वारा यशसा यश प्राप्ति द्वारा श्रिया ऐश्वर्येण लसन्तः ऐश्वर्यं प्राप्नुवन्तः नराः मनुष्याः समयं नयन्तु समयं यापयन्तु। यश प्राप्ति द्वारा, साहित्य सेवन द्वारा, विज्ञान वर्धन द्वारा यश माध्यमेन श्रिया प्राप्नुवन्तः समयं कालं सर्वेपि नराः नयन्तु यापयन्तु। कलह विवादेन मनुष्याः समयं न यापयन्तु। हे भगवन्, मम देशे सर्वे सुखिनः भवन्तु। आढ्यः भवतु, धनाढ्यः, समृद्धः भवतु अथवा दरिद्रः भवतु, संसारस्य भारतस्य कोऽपि नागरिकः समृद्धः भवतु अथवा दरिद्रः, देशः भारतदेशः पिता इव सर्वेषां प्रियः भवतु। चित्ते अंतःकरणे स्वदेशमानं भारतदेशस्य सम्मानं गौरवं मानिनः स्वाभिमानिनः जनाः न हि त्यजन्तु, कदापि न जहतु, जहता जहतु अर्थात न त्यजन्तु, त्यागं न कुर्वन्तु। हे भगवान, मदीय देशे सर्वे सुखिनः भवन्तु। विश्वम्भरः, हे परमपिता परमेश्वर, भगवान विश्वम्भरः अस्ति, विश्वं विभर्ति तच्छीलः। भगवान विश्वं पालयति। हे विश्वपालक, त्वमेव ननु विश्वपालकोऽसि, निश्चित रूपेण भवान एव समस्त विश्वस्य पालकः असि। भवानेव भवति, त्वामेव विश्वपालकं भवन्तमेव भारतीयाः समस्त भारतदेशीयाः नागरिकाः भूतिप्रदं, त्वामेव भूतिप्रदं, भूतिनाम् ऐश्वर्यप्रदायकं त्वामेव भवन्तमेव सर्वे भारतीयाः नमन्तु नमस्कुर्वन्तु। हे भगवन्, मदीय देशे सर्वे सुखिनः भवन्तु। प्रिय छात्राः, प्रिय संस्कृतानुरागिणः महानुभावाः, संस्कृत भाषायाः एषा प्रार्थना अस्ति। एतां प्रार्थनां यथा भवन्तः गातुम् इच्छन्ति, भिन्न भिन्न स्वरैः तथा गातुं शक्नुवन्ति। अहं किञ्चित् प्रयत्नं करोमि, भवन्तः अपि अनुगायनं मनसि कर्तुं शक्नुवन्ति। भगवन् मदीय देशे सुखिनो जना भवन्तु, मेधाविनश्च सर्वे गुणशालिनो भवन्तु। भगवन् मदीय देशे सुखिनो जना भवन्तु, मेधाविनश्च सर्वे गुणशालिनो भवन्तु। विश्वेश विश्वमूर्ते करुणा तथा विधेया, स्वाधीन भारतेऽस्मिन् मुदिताः सुखं वसन्तु। भगवन् मदीय देशे सुखिनो जना भवन्तु। पूज्यस्व पूर्वजानां प्रीतिं
प्रशस्त नीतिं निज संस्कृतिं पुराणीं सुधियो न विस्मरन्तु भगवन् मदीय देशे सुखिनो जना भवन्तु सर्वज्ञ हे दयालो कुरु भारते प्रसादम् गेहे शुगोरसानां सरितः पुनः सरन्तु भगवन् मदीय देशे सुखिनो जना भवन्तु भवतु प्रभोस्मदीया भूमिः सदान्नपूर्णा स्वावलम्बनस्य सर्वे पाठं पुनः पठन्तु भगवन् मदीय देशे सुखिनो जना भवन्तु साहित्य सेवनेन विज्ञानवर्धनेन यशसा श्रियालसन्तः समयं नराः नयन्तु भगवन् मदीय देशे सुखिनो जना भवन्तु आड्योऽथवा दरिद्रो देशः प्रियः पितेव चित्ते स्वदेशमानं नहि मानिनस्त्यजन्तु भगवन् मदीय देशे सुखिनो जना भवन्तु विश्वम्भरत्वमेव ननु विश्वपालकोऽसि त्वामेव भारतीया भूते प्रदं नमन्तु भगवन् मदीय देशे सुखिनो जना भवन्तु। इदानीम् अन्यस्वरेण गायामः। भगवन् मदीय देशे सुखिनो जनाः भवन्तु मेधाविनाश्च सर्वे गुणशालिनो भवन्तु विश्वेश विश्वमूर्ते करुणा तथा विधेया स्वाधीन भारतेऽस्मिन् मुदिताः सुखं वसन्तु भगवन् मदीय देशे सुखिनो जनाः भवन्तु पूज्यस्व पूर्वजानां रीतिं प्रशस्तनीतिं निज संस्कृतिं पुराणीं सुधियो न विस्मरन्तु भगवन् मदीय देशे सुखिनो जनाः भवन्तु सर्वज्ञ हे दयालो कुरु भारते प्रसादम् गेहेषु गोरसानां
सरितः पुनः सरन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। भवतु प्रभोस्मदीया भूमिः सदान्नपूर्णा स्वावलम्बनस्य सर्वे पाठं पुनः पठन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। साहित्यसेवनेन विज्ञानवर्धनेन यशसा श्रियालसन्तः समयं नराः नयन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। आढ्योऽथवा दरिद्रो देशः प्रियः पितेव चित्ते स्वदेशमानम् न हि मानिनस्त्यजन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। विश्वम्भरत्वमेव ननु विश्वपालकोऽसि त्वामेव भारतीया भूतिप्रदं नमन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। मेधाविनाश्च सर्वे गुणशालिनो भवन्तु। पुनः अन्य प्रकारेण एकवारं पुनः गायामः। भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। विश्वेश विश्वमूर्ते करुणा तथा विधेया स्वाधीन भारतेऽस्मिन् मुदिताः सुखं वसन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। पूज्यस्व पूर्वजानां रीतिं प्रशस्तनीतिम् पूज्यस्व पूर्वजानां रीतिं प्रशस्तनीतिं निज संस्कृतिं पुराणीं सुधियो न विस्मरन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। सर्वज्ञ हे दयालो कुरु भारते प्रसादम् सर्वज्ञ हे दयालो कुरु भारते प्रसादम् गेहेषु गोरसानां सरितः पुनः सरन्तु भगवन्मदीयदेशे सुखिनो जनाः भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। भवतु प्रभोस्मदीया भूमिः सदान्नपूर्णा भवतु प्रभोस्मदीया भूमिः सदान्नपूर्णा स्वावलम्बनस्य सर्वे
पाठं पुनः पठन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। साहित्यसेवनेन विज्ञानवर्धनेन साहित्यसेवनेन विज्ञानवर्धनेन यशसा श्रियालसन्तः समयं नरानयन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। आढ्योऽथवा दरिद्रो देशः प्रियः पितेव। आढ्योऽथवा दरिद्रो देशः प्रियः पितेव। चित्ते स्वदेशमानं नहि मानिनस्त्यजन्तु। चित्ते स्वदेशमानं नहि मानिनस्त्यजन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। विश्वम्भरत्वमेव ननु विश्वपालकोऽसि। विश्वम्भरत्वमेव ननु विश्वपालकोऽसि। त्वामेव भारतीया भूतिप्रदं नमन्तु। त्वामेव भारतीया भूतिप्रदं नमन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु। एकम् इतोपि अस्ति। भगवन्मदीयदेशे सुखिनो जना भवन्तु भवन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु भवन्तु। भगवन्मदीयदेशे विश्वेश विश्वमूर्ते करुणा तथा विधेया। स्वाधीन भारतेऽस्मिन् मुदिता सुखं वसन्तु वसन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु भवन्तु। भगवन्मदीयदेशे पूज्यस्व पूर्वजानां प्रीतिं प्रशस्तनीतिं। पूज्यस्व पूर्वजानां प्रीतिं प्रशस्तनीतिं। निज संस्कृतिं पुराणीं सुधियो न विस्मरन्तु विरन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु भवन्तु। भगवन्मदीयदेशे सर्वज्ञ हे दयालो कुरु भारते प्रसादम्। सर्वज्ञ हे दयालो कुरु भारते प्रसादम्। गेहेषु गोरसानां सरितः पुनः सरन्तु सरन्तु। भगवन्मदीयदेशे सुखिनो जना भवन्तु भवन्तु। मेधाविनश्च सर्वे गुणशालिनो भवन्तु भवन्तु। भगवन्मदीयदेशे भवतु प्रभोस्मदीया भूमिः सदान्नपूर्णा। भवतु प्रभोस्मदीया भूमिः सदान्नपूर्णा। स्वावलम्बनस्य सर्वे
स्वावलम्बनस्य सर्वे। पाठं पुनः पठन्तु पठन्तु भगवन्मदीयदेशे। सुखिनो जना भवन्तु भवन्तु भगवन्मदीयदेशे। साहित्यसेवनेन विज्ञानवर्धनेन। साहित्यसेवनेन विज्ञानवर्धनेन यशसा श्रिया लसन्तः। यशसा श्रिया लसन्तः। समयं नरा नयन्तु नयन्तु भगवन्मदीयदेशे। सुखिनो जना भवन्तु भवन्तु भगवन्मदीयदेशे। आढ्योऽथवा दरिद्रो देशः प्रियः पितेव। आढ्योऽथवा दरिद्रो देशः प्रियः पितेव। चित्ते स्वदेशमानम्। चित्ते स्वदेशमानम्। नहि मानिनस्त्यजन्तु त्यजन्तु भगवन्मदीयदेशे। सुखिनो जना भवन्तु भवन्तु भगवन्मदीयदेशे। विश्वम्भरा त्वमेव ननु विश्वपालकोऽसि। विश्वम्भरा त्वमेव ननु विश्वपालकोऽसि। त्वामेव भारतीया। त्वामेव भारतीया। भूतिप्रदं नमन्तु नमन्तु भगवन्मदीयदेशे। सुखिनो जना भवन्तु भवन्तु भगवन्मदीयदेशे। प्रिय संस्कृतानुरागिणः, एतत्तु अङ्गुलिगणकानि सन्ति। इतोपि यदि भवन्तः यत्नं विधास्यन्ति, किञ्चित् चिन्तनं करिष्यन्ति, तर्हि एषा प्रार्थना अद्भुता उत्कृष्टा प्रार्थना अस्ति। यथा भवन्तः गातुम् इच्छन्ति, येन स्वरेण गातुम् इच्छन्ति, तथा भवन्तः गातुं शक्नुवन्ति। यथा भवताम् इच्छा तथा गायनं कर्तव्यम्, अभ्यासः करणीयः। प्रत्येकं छात्रः एतां प्रार्थनां कण्ठस्थी कुर्यात्। एषा पूजा अस्ति, परमेश्वरस्य साक्षात् भक्ति अस्ति। अस्तु, नमो नमः। वयं पुनः अग्रिमं किञ्चित् अन्यत् संस्कृत गीतं स्वीकृत्य, संस्कृत कार्यक्रम स्वीकृत्य पुनः भवतां समक्षम् उपस्थिता भवामः। तावत् भवद्भ्यः सर्वेभ्यः नमो नमः।